श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। मातृपञ्चकम् आस्तां तावदियं प्रसूतिसमये दुर्वारशूलभ्यता नैरुच्यं तनुशोषणं मलमयी शय्या च सांवत्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्य छवो दातुं निष्कृतिमुन्नतोऽपि तनयः तस्यै जनन्यै नमः। गुरुकुलमुपसृत्य स्वप्नकाले तु दृष्ट्वा यति समुचितवेषं प्रारुदो मां त्वमुच्चैः गुरुकुलमत सर्वं पारुदत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। न दत्तं मातस्ते मरणसमये तोयमपि वा स्वदा वा नो दता मरणदिवसे श्राद्धविधिना न जप्तो मातस्ते मरणसमये तारकमनुः अकाले सम्प्राप्ते मयि कुरु दयां मातरतुलाम्। मुक्तामणिस्त्वं नयनं ममेति राजेति जीवेति चिरं सुतत्वम् इत्युक्तवत्स्यास्तव वाचि मतः ददाम्यहं तड्डुलमेष शुष्कम् अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यदवोच उच्चैः कृष्णेति गोविन्द हरे मुखेन्द्यत्योः जनन्यै रचितोऽयमञ्जलिः इति मातृपञ्चकं समाप्तम्।